Spine straight. Close your eyes. Take a deep breath in and exhale. Take a deep breath in and exhale. Take a deep breath in. Hold it there. Oh. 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 Om Shri Ganeshaya Namaha. Om Shri Saraswatyai Namaha. Om Shri Gurubhyo Namaha. Samasta Jana Kalyane Niratam Karunamayam Namami Chinmayam Devam Sadgurum Brahma Vidvaram Sadgurum Brahma Vidvaram Yo antah pravishya mama vachamimam prasuptam सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम् प्राणान्नमो भगवते पुरुषाय तुभ्यम् श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् ॐ दशमः सर्गः सुमन्त्रश्चोदितो राज्ञा प्रोवाचेदं वचस्तदा यथर्षशृङ्गस्त्वानीतः येनोपायेन मन्त्रिभिः तन्मे निगदितं सर्वं शृणु मे मन्त्रिभिः सह रोमपादमुवाचेदं सहामात्यः पुरोहितः उपायो निरपायोऽयम् अस्माभिरभिचिन्तितः ऋष्यशृङ्गो वनचरः तपस्वाध्याय संयुतः अनभिज्ञस्तु नारीणां विषयाणां सुखस्य च इन्द्रियार्थैरभिमतैः नरचित्तप्रमाथिभिः पुरमानाय इष्यामः क्षिप्रं चाध्यवसीयताम् गणिकास्तत्र गच्छन्तु रूपवत्यस्वलङ्कृताः प्रलोभ्य विविधोपायैः आनेष्यन्तीह सत्कृताः. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Valmiki Ramayana session. We are in Balakanda's Dashama Sargaha. We have seen the first 5 mantras. We have seen how Rishyashringa is getting lured to marry Shanta. So we are continuing from mantra number 6. Volunteers, please raise your hands. Okay. Lalita Balasubramanian ji. श्रुत्वा तथेति राजा च श्रुत्वा तथेति राजा च प्रत्युवाच पुरोहितम् प्रत्युवाच पुरोहितम् पुरोहितो मन्त्रिणश्च तदा चक्रुश्च ते तथा
श्रुत्वा तथेति राजा च प्रत्युवाच पुरोहितं पुरोहितो मन्त्रिणश्च तदा चक्रुश्च ते तथा श्रुत्वा तथेति राजा च प्रत्युवाच पुरोहितं say पुरोहितो again मन्त्रिण pratyuvacha pratyuvacha say again pratyuvacha like that it is being it is short pratyuvacha short श्रुत्वा तथेति राजा च प्रत्युवाच पुरोहितं पुरोहितो मन्त्रिणश्च तदा चक्रुश्च ते तथा ऋत्वा तथेति राजा च प्रत्युवाच पुरोहितं पुरोहितो मन्त्रिणश्च तदा चक्रुश्च ते तथा वारमुख्यास्तु तच्छ्रुत्वा वारमुख्यासु तच्छ्रुत्वा तच्छ्रुत्वा वारमुख्यासु तच्छ्रुत्वा तच्छ्रु छ्रु वारमुख्यासु तच्छ्रुत्वा वनं विविशुर्महत् वनं प्रविविशुर्महत् आश्रमस्याविदूरेऽस्मिन् आश्रमस्य विदूरेऽस्मिन् यत्नं कुर्वन्ति दर्शने यत्नं कुर्वन्ति दर्शने ऋषेः पुत्रस्य धीरस्य ऋषेः पुत्रस्य धीरस्य नित्यमाश्रमवासिनः नित्यमाश्रमवासिनः पितुः स नित्यसन्तुष्टः पितुः स नित्यसन्तुष्टः नातिचक्राम चाश्रमात् नातिचक्राम चाश्रमात् वारमुख्यास्तु तच्छ्रुत्वा वनं प्रविविशुर्महत् वारमुख्यासु तच्छ्रुत्वा वनं प्रविविशुर्महत् आश्रमस् ओके वारमुख्यासु तच्छ्रुत्वा वनं प्रविविशुर्महत् आश्रमस्याविदूरेऽस्मिन् यत्नं कुर्वन्ति दर्शने आश्रमस्य विदूरेऽस्मिन् यत्नं कुर्वन्ति दर्शने ऋषेः पुत्रस्य धीरस्य नित्यमाश्रमवासिनः ऋषेः पुत्रस्य धीरस्य नित्यमाश्रमवासिनः पितुः स नित्यसन्तुष्टः नातिचक्राम चाश्रमात् पितुः स नित्यसन्तुष्टः नातिचक्राम चाश्रमात् वारमुख्यासु तच्छ्रुत्वा वनं प्रविविशुर्महत् आश्रमस्य विदूरेऽस्मिन् यत्नं कुर्वन्ति दर्शने ऋषेः पुत्रस्य धीरस्य नित्यमाश्रमवासिनः पितुः स नित्यसन्तुष्टः नातिचक्राम चाश्रमात् वारमुख्यास्तु तच्छ्रुत्वा वनं प्रविविशुर्महत् आश्रमस्य विदूरेऽस्मिन् यत्नं कुर्वन्ति दर्शने ऋषेः पुत्रस्य धीरस्य नित्यमाश्रमवासिनः पितुः स नित्यसन्तुष्टः नातिचक्राम चाश्रमात् न तेन जन्म प्रभृति न तेन जन्म प्रभृति द्वित्वा न तेन जन्म प्रभृति दृष्टपूर्वं तपस्विना दृष्टपूर्वं तपस्विना स्त्री वा पुमान् वा यच्चान्यत् स्त्री वा पुमान् वा यच्छान्यत् सत्त्वन्नगरराष्ट्रजम् सत्त्वन्नगरराष्ट्रजम् न तेन जन्म प्रभृति दृष्टपूर्वं तपस्विना स्त्री वा पुमान् वा यच्चान्यत् सत्त्वन्नगरराष्ट्रजम् न तेन जन्म प्रभृति दृष्टपूर्वं तपस्विना
स्त्री वा पुमान् वा यच्छान्यत् सत्वं नगरराष्ट्रजम् सत्त्वम् अनुस्वारात् नकार न तेन जन्म प्रभृति दृष्टपूर्वं तपस्विना स्त्री वा पुमान् वा यच्चान्यत् सत्त्वं नगरराष्ट्रजम् ततः कदाचित् तन्देशम् ततः कदाचित् तन्देशम् आजगाम यदृच्छया आजगाम यदृच्छया भाण्डकसुतस्तत्र विभाण्डकसुतस्तत्र ताश्चापश्यद्वराङ्गनाः ताश्चापश्यद्वराङ्गनाः ततः कदाचित् तन्देशम् आजगाम यदृच्छया ततः कदाचित् तन्देशाम् आजगाम यदृच्छया विभाण्डकसुतस्तत्र ताश्चापश्यद्वराङ्गनाः विभाण्डकस्तुस्तत्र ताश्चापश्यद्वराङ्गनाः ततः कदाचित् तन्देशम् ततः कदाचित् तन्देशम् आजगाम यदृच्छया विभाण्डकस्तुस्तत्र ताश्चापश्यद्वराङ्गनाः विभाण्डक that line विभाण्डकस्तुस्तत्र विभाण्डक विभाण्डकसुतस्तत्र okay विभाण्डकसुतस्तत्र ताश्चापश्यद्वराङ्गनाः ततः कदाचित् तन्देशम् आजगाम यदृच्छया विभाण्डकसुतस्तत्र ताश्चापश्यद्वराङ्गनाः ताश्चित्रवेषाः प्रमदाः ताश्चित्रवेषाः प्रमदाः प्रमदाः ताश्चित्रवेषः प्रमदाः प्रमदाः no प्रमदाः प्रमदाः ताश्चित्रवेषः प्रमदाः गायन्त्यो मधुरस्वरम् गायन्त्यो मधुरस्वरम् ऋषिपुत्रमुपागम्य ऋषिपुत्रमुपागम्य सर्वावचनमब्रुवन् ताश्चित्रवेषाः प्रमदाः गायन्त्यो मधुरस्वरम् ताश्चित्रवेषः प्रमदाः गायन्त्यो मधुरस्वरम् ऋषिपुत्रमुपागम्य सर्वावचनमब्रुवन् ऋषिपुत्रमुपागम्य सर्वावचनमब्रुवन् ताश्चित्रवेषाः प्रमदाः गायन्त्यो मधुरस्वरम् ऋषिपुत्रमुपागम्य सर्वावचनमब्रुवन् ताश्चित्रवेषाः प्रमदाः गायन्त्यो मधुरस्वरम् ऋषिपुत्रमुपागम्य सर्वावचनमब्रुवन् कस्त्वं किं वर्तसे ब्रह्मन् न एण्डिङ्ग् कस्त्वं किं वर्तसे ब्रह्मन् ज्ञातुमिच्छामहे वयम् ज्ञातुमिच्छामहे वयम् एकस्त्वं विजने दूरे एकस्त्वं विजने दूरे वने चरसि शंसनः वने चरसि शंसनः कस्त्वं किं वर्तसे ब्रह्मन् ज्ञातुमिच्छामहे वयम् कस्त्वं किं वर्तसे ब्रह्मन् ज्ञातुमिच्छामहे वयम् एकस्त्वं विजने दूरे वने चरसि शंसनः एकस्त्वं विजने दूरे वने चरसि शंसनः कस्त्वं किं वर्तसे ब्रह्मन् ज्ञातुमिच्छामहे वयम् एकस्त्वं विजने दूरे वने चरसि शंसनः
कस्त्वं किं वर्तसे ब्रह्मन् ज्ञातुमिच्छामहे वयम् एकस्त्वं विजने दूरे वने चरसि शंसनः विद्या जी अदृष्टरूपास्तास्तेन अदृष्टरूपास्तास्तेन काम्यरूपावने स्त्रियः काम्यरूपा वने स्त्रियः हार्दात्तस्य मतिर्जाता हार्दात्तस्य मतिर्जाता आख्यातुं पितरं स्वकम् आख्यातुं पितरं स्वकम् मतिर्जाताः we should do. हार्दात्तस्य मतिर्जाताः आख्यातुं पितरं स्वकम् Yeah, Visarga should give it, I think. Yeah, Visarga you give. अदृष्टरूपास्तास्तेन काम्यरूपावने स्त्रियः Am I audible? अदृष्टरूपास्तास्तेन काम्यरूपावने स्त्रियः अदृष्टरूपास्तास्तेन काम्यरूपा वने स्त्रियः हार्दात्तस्य मतिर्जाताः आख्यातुं पितरं स्वकम् हार्दात्तस्य मतिर्जाताः आख्यातुं पितरं स्वकम् अदृष्टरूपस्तास्तेन काम्यरूपा वने स्त्रियः हार्दात्तस्य मतिर्जाताः आख्यातुं पितरं स्वकम् अदृष्टरूपास्तास्तेन काम्यरूपावने स्त्रियः हार्दात्तस्य मतिर्जाताः आख्यातुं पितरं स्वकं पिता विभाण्डकोऽस्माकम् पिता विभाण्डकोऽस्माकम् तस्याहं सुत औरसः तस्याहं सुत औरसः ऋष्यशृङ्ग इति ख्यातम् ऋष्यशृङ्ग इति ख्यातम् नामकर्म च मे भुवि नामकर्म च मे भुवि पिता विभाण्डकोऽस्माकं तस्याहं सुत औरसः पिता विभाण्डकोऽस्माकं तस्याहं सुत औरसः ऋष्यशृङ्ग इति ख्यातं नामकर्म च मे भुवि ऋष्यशृङ्ग इति ख्यातं नामकर्म च मे भुवि पिता विभाण्डकोऽस्माकं तस्याहं सुत औरसः ऋष्यशृङ्ग इति ख्यातं नामकर्म च मे भुवि पिता विभाण्डकोऽस्माकं तस्याहं सुत औरसः ऋष्यशृङ्ग इति ख्यातं नामकर्म च मे भुवि इहाश्रमपदोऽस्माकम् इहाश्रमपदोऽस्माकं समीपे शुभदर्शनाः समीपे शुभदर्शनाः करिष्येवोऽत्र पूजां वै करिष्येवोऽत्र पूजां वै सर्वेषां विधिपूर्वकम् सर्वेषां विधिपूर्वकम् इहाश्रमपदोऽस्माकं समीपे शुभदर्शनाः इहाश्रमपदोऽस्माकं समीपे शुभदर्शनाः करिष्येवोऽत्र पूजां वै सर्वेषां विधिपूर्वकम् करिष्येवोऽत्र पूजां वै
सर्वेषां विधिपूर्वकम् इहाश्रमपदोऽस्माकं समीपे शुभदर्शनाः करिष्येवोऽत्र पूजां वै सर्वेषां विधिपूर्वकम् इहाश्रमपदोऽस्माकं समीपे शुभदर्शनाः करिष्ये वोऽत्र पूजां वै सर्वेषां विधिपूर्वकम् ऋषिपुत्रवचः श्रुत्वा ऋषिपुत्रवचः श्रुत्वा सर्वासां मतिरासवै सर्वासां मतिरासवै तदाश्रमपदं द्रष्टुम् तदाश्रमपदं द्रष्टुम् पद not पत तदाश्रमपदं द्रष्टुम् जग्मुः सर्वास्ततोऽङ्गनाः जग्मुः सर्वास्ततोऽङ्गनाः ऋषिपुत्रवचः श्रुत्वा सर्वासां मतिरासवै ऋषिपुत्रवचः श्रुत्वा सर्वासां मतिरासवै तदाश्रमपदं द्रष्टुं जग्मुः सर्वास्ततोऽङ्गनाः तदाश्रमपदं द्रष्टुं जग्मुः सर्वास्ततोऽङ्गनाः ऋषिपुत्रवचः श्रुत्वा सर्वासां मतिरासवै तदाश्रमपदं द्रष्टुं जग्मुः सर्वास्ततोऽङ्गनाः ऋषिपुत्रवचः श्रुत्वा सर्वासां मतिरासवै तदाश्रमपदं द्रष्टुं जग्मुः सर्वास्ततोऽङ्गनाः गतानां तु ततः पूजाम् ऋषिपुत्रश्चकारः इदमर्घ्यमिदं पाद्यम् इदं मूलं फलं च नः इदं मूलं फलं च नः गतानां तु ततः पूजा ऋषिपुत्रश्चकारः गतानां तु ततः पूजां गतानां तु ततः पूजां ऋषिपुत्रश्चकारः इदमर्घ्यमिदं पाद्यम् इदं मूलं फलं च नः इदमर्घ्यमिदं पाद्य इदं मूलं फलं च नः गतानां तु ततः पूजां ऋषिपुत्रश्चकारः इदमर्घ्यमिदं पाद्यम् इदं मूलं फलं च नः गतानां तु ततः पूजा ऋषिपुत्रश्चकारः इदमर्घ्यमिदं पाद्यम् इदं मूलं फलं च नः प्रतिगृह्यतु तां पूजाम् सर्वा एव समुत्सुकाः ऋषेर्भीताश्च शीघ्रन्तु गमनाय मतिं दधुः प्रतिगृह्यतु तां पूजां सर्वा एव समुत्सुकाः प्रतिगृह्यतु तां पूजां सर्वा एव समुत्सुकाः ऋषेर्भीताश्च शीघ्रन्तु गमनाय मतिं दधुः ऋषेर्भीताश्च शीघ्रन्तु गमनाय मतिं दधुः प्रतिगृह्यतु तां पूजां सर्वा एव समुत्सुकाः ऋषेर्भीताश्च शीघ्रन्तु गमनाय मतिं दधुः
प्रतिगृह्यतु तां पूजां सर्वा एव समुत्सुकाः रेषेर्भीताश्च शीघ्रं तु गमनाय मतिं दधुः अस्माकमपि मुख्यानि अस्माकमपि मुख्यानि फलानि इमानि हे द्विज फलानि मानि हे द्विज गृहाण विप्रभद्रन्ते गृहाण विप्रभद्रन्ते भक्षयस्व च माचिरम् भक्षयस्व च माचिरम् अस्माकमपि मुख्यानि फलानि इमानि हे द्विज अस्माकमपि मुख्यानि फलानि इमानि हे द्विज गृहाण विप्रभद्रन्ते भक्षयस्व च माचिरम् गृहाण विप्रभद्रन्ते भक्षयस्व च माचिरम् अस्माकमपि मुख्यानि फलानि इमानि हे द्विज गृहाण विप्रभद्रन्ते भक्षयस्व च माचिरम् अस्माकमपि मुख्यानि फलानि इमानि हे द्विज गृहाण विप्रभद्रन्ते भक्षयस्व च माचिरम् सचिव जी ततस्तास्तं समालिङ्ग्य You can unmute yourself, Sachin. No, it's unmuted, but the volume is not heard. You are unmuted, but audio is not connected. No, audio is not there. No, audio is not there. We don't hear anything. Have you fitted any mic separately or something? Guruji, sometimes if you exit and come back again, it works because sometimes it happens so that the volume Okay. is So not then, audible. Sajid ji, you will figure out this and then we will come back to you. Radha Krishnan ji, you can come in. ततस्तास्तं समालिङ्ग्य ततस्तास्तं समालिङ्ग्य सर्वा हर्षसमन्विताः सर्वा हर्षसमन्विताः मोदकान् प्रददुस्तस्मै मोदकान् प्रददुस्तस्मै भक्ष्यांश्च विविधान् क्षुभान् भक्ष्यांश्च विविधाश्चुमान् विविधान् क्षुभान् भक्ष्यांश्च विविधाश्चुमान् चुभान् ततस्तास्तं समालिङ्ग्य सर्वा हर्षसमन्विताः ततस्तास्तं समालिङ्ग्य सर्वा हर्षसमन्विताः मोदकान् प्रददुस्तस्मै भक्ष्यांश्च विविधान् क्षुभान् मोदकान् प्रददुस्तस्मै भक्ष्यांश्च विविधान् शुभान् ततस्तास्तं समालिङ्ग्य सर्वा हर्षसमन्विताः मोदकान् प्रददुस्तस्मै भक्ष्यांश्च विविधान् शुभान् ततस्तास्तं समालिङ्ग्य सर्वा हर्षसमन्विताः मोदकान् प्रददुस्तस्मै भक्ष्यांश्च विविधान् क्षुभान् तानि चास्वाद्य तेजस्वी फलानीति स्म मन्यते। 'फलानीति स्म मन्यते'
अनास्वादितपूर्वाणि अनास्वादितपूर्वाणि वने नित्यनिवासिनाम् वने नित्यनिवासिनाम् आपृच्छ च तदा विप्रम् आवृच्छ च तदा विप्रम् व्रतचर्यान् निवेद्य च व्रतचर्यान् निवेद्य च गच्छन्ति स्म पदेशाप्ताः गच्छन्ति स्म पदेशाप्ताः भीतास्तस्य पितुस्त्रियः भीदास्तस्य पितुश्रियः श्रियः नो स्त्रियः पितुस्त्रियः भि- yeah. गच्छन्ति स्म पदेशाप्ताः भीदास्तस्य पितुस्त्रियः तानि चास्वाद्य तेजस्वी फलानीति स्म मन्यते तानि च तान् तानि चास्वाद्य तेजस्वी फलानि स्म मन्यते अनास्वादितपूर्वाणि वने नित्यनिवासिनाम् अनास्वादितपूर्वाणि वने नित्यनिवासिनाम् आपृच्छ च तदा विप्रम् व्रतचर्यान् निवेद्य च आवृच्छ च तदा विप्रम् व्रतचर्यां निवेद्य च चर्यान् अनुस्वरस्नकार गच्छन्ति स्म पदेशात्ताः भीतास्तस्य पितुस्त्रियः गच्छन्ति स्म पदेशात्ताः भीदास्तस्य पितुस्त्रियः तानि चास्वाद्य तेजस्वी फलानि स्म मन्यते अनास्वादितपूर्वाणि वने नित्यनिवासिनाम् आपृच्छ च तदा विप्रम् व्रतचर्यान् निवेद्य च गच्छन्ति स्म पदेशात्ताः भीदास्तस्य पितुस्त्रियः तानि चास्वाद्य तेजस्वी फलानीति स्म मन्यते अनास्वादितपूर्वाणि वने नित्यनिवासिनाम् आपृच्छ्य च तदा विप्रम् व्रतचर्यान् निवेद्य च गच्छन्ति स्म पदेशात्ताः भीतास्तस्य पितुस्त्रियः गतासु तासु सर्वासु गदासु सर्वासु काश्यपस्यात्मजो द्विजः स्यात्मजो द्विजः अस्वस्थिर्दयश्चासीत् Okay, my internet is again unstable. I hope I'm audible now. अस्वस्थहृदयश्चासीत् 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 दुःखाच्च परिवर्तते दुःखा च परिवर्तते गतासु तासु सर्वासु काश्यपस्यात्मजो द्विजः गदासु तासु सर्वासु काश्यपस्यात्मजो द्विजः स्वस्थहृदयश्चासीत् दुःखाच्च परिवर्तते मस्तहृदयश्चासीत् दुःखा च परिवर्तते गदासु तासु सर्वासु काश्यपस्यात्मजो द्विजः अस्वस्थहृदयश्चासीत् दुःखा च परिवर्तते गतासु तासु सर्वासु
काश्यपस्यात्मजो द्विजः अस्वस्थहृदयश्चासीत् दुःखाच्च परिवर्तते ततोपरेद्युस्तं देशम् तदोपरेद्युस्तं देशम् अनुस्वर आजगाम स वीर्यवान् आजगाम स वीर्यवान् हाण्डकसुतः श्रीमान् विभाण्टकसुतः श्रीमान् मनसा चिन्तयन् मुहुः मनसा चिन्तयन् मुहुः मनोज्ञायत्र तादृष्टाः मनोज्ञा तत्र तादृष्टाः वारमुख्यास्वलङ्कृताः वारमुख्यास्वलङ्कृताः दृष्ट्वैव च ततो विप्रम् दृष्ट्वैव च ततो विप्रम् आयान्तो हृष्टमानसाः मायान्तौ हृष्टमानसाः उपसृत्य ततः सर्वाः उपसृत्य ततः सर्वाः तास्तमूचुरिदं वचः तास्तमूचुरिदं वचः अनुस्वरस्व एह्याश्रमपदं सौम्य एह्याश्रमपदं सौम्य अस्माकमिति चाब्रुवन् अस्माकमिति चाब्रुवन् ततो परेद्युस्तं देशम् आजगाम स वीर्यवान् ततोपरेद्युस्तं सन्देशम् आजगाम स वीर्यवान् something wrong again. ततोपरेद्युस्तं देशम् Correct. आजगाम स वीर्यवान् विभाण्डकसुतः श्रीमान् मनसा चिन्तयन् मुहुः विभाण्डकसुतः श्रीमान् मनसा चिन्तयन् मुहुः मनोज्ञायत्र तादृष्टाः मनोज्ञायत्र तादृष्टाः वारमुख्यास्वलङ्कृताः वारमुख्यास्वलङ्कृताः दृष्ट्वैव च ततो विप्रम् दृष्ट्वैव च ततो विप्रम् आयान्तौ हृष्टमानसाः आयान्तौ दृष्टमानसाः उपसृत्य ततः सर्वाः तास्तमूचुरिदं वचः तास्तमूचुरिदं वचः एह्याश्रमपदं सौम्य अस्माकमिति चाब्रुवन् एह्याश्रमपदं सौम्य अस्माकमिति चाब्रुवन् तदोपरेद्युस्तं देशम् आजगाम स वीर्यवान् विभण्डकसुतः श्रीमान् मनसा चिन्तयन् मुहुः मनोज्ञायत्र तादृष्टाः वारमुख्यास्वलङ्कृताः दृष्टैव च ततो विप्रम् आयन्तां हृष्टमानसाः उपसृत्य ततः सर्वाः तास्तमूचुरिदं वचः एह्याश्रमपदं सौम्य अस्माकमिति चाब्रुवन्
ततोपरेद्युस्तन्देशम् आजगाम स वीर्यवान् विभाण्डकसुतः श्रीमान् मनसा चिन्तयन्मुहुः मनोज्ञा यत्र तादृष्टाः वारमुख्यास्वलङ्कृताः दृष्ट्वैव च ततो विप्रम् आयान्तौ हृष्टमानसाः उपसृत्य ततः सर्वाः तास्तमूचुरिदं वचः एह्याश्रमपदं सौम्य अस्माकमिति चाब्रुवन्. Sajeev ji, your mic is started. I think so. Now? Yes, yes, Okay. yes, audible, yes. चित्राण्यत्र बहूनि स्युः चित्राण्यत्र बहूनि स्युः मूलानि च फलानि च मूलानि च फलानि च तत्राप्येष विशेषेण तत्राप्येष विशेषेण विधिर्हि भविता ध्रुवम्. विधिर्हि भविता ध्रुवम्. चित्राण्यत्र बहूनि स्युः मूलानि च फलानि च. चित्राण्यत्र बहूनि स्युः मूलानि च फलानि च. मूलानि, are you saying ngani instead of ni? मूलानि च फलानि च तत्राप्येष विशेषेण विधिर्हि भविता ध्रुवम्. तत्राप्येष विशेषेण विधिर्हि भविता ध्रुवम्. चित्राण्यत्र बहूनि स्युः मूलानि च बहूनि फलानि. स्युः. चित्राण्यत्र बहूनि स्युः मूलानि च फलानि च तत्राप्येष विशेषेण विधिर्हि भविता ध्रुवम्. चित्राण्यत्र बहूनि स्युः मूलानि च फलानि च तत्राप्येष विशेषेण विधिर्हि भविता ध्रुवम्. श्रुत्वा तु वचनं तासाम् सर्वासां हृदयङ्गमम् गमनाय मतिं चक्रे तञ्चनिन्युस्तथा स्त्रियः श्रुत्वा तु वचनं तासां सर्वासां हृदयङ्गमम् गमनाय मतिं चक्रे तञ्चनिन्युस्तथा स्त्रियः श्रुत्वा तु वचनं तासां सर्वासां हृदयङ्गमम् गमनाय मतिं चक्रे तञ्चनिन्युस्तथा स्त्रियः. श्रुत्वा तु वचनं तासां सर्वासां हृदयङ्गमम् गमनाय मतिं चक्रे तञ्चनिन्युस्तथा स्त्रियः. तत्र चानीयमाने तु विप्रे तस्मिन् महात्मनि ववर्ष सहसा देवः जगत्प्रह्लादयंस्तदा. Oh, Prahlada. I said Prahlada. Sorry. So I didn't see the lo. I saw the ro over there. Never mind. Tatra chaniyamane tu vipre tasmin mahatmani. तत्र चानीयमाने तु विप्रे तस्मिन् महात्मनि ववर्ष सहसा देवः जगत्प्रह्लादयंस्तदा. ववर्ष सहसा देवः जगत्प्रह्लादयंस्तदा. तत्र चानीयमाने तु विप्रे तस्मिन् महात्मनि ववर्ष सहसा देवः जगत्प्रह्लादयंस्तदा. तत्र चानीयमाने तु विप्रे तस्मिन् महात्मनि ववर्ष सहसा देवः
जगत्प्रह्लादयंस्तदा वर्षेणैवागतं विप्रम् वर्षेणैवागतं विप्रं तापसंसनराधिपः तापसंस नराधिपः प्रत्युद्गम्य मुनिं प्रह्वः प्रत्युद्गम्य मुनिं प्रव्यः वः प्रह्वः प्रह्वः प्रत्युद्गम्य मुनिं प्रव्यः शिरसा च महीं गतः शिरसा च महीं गतः वर्षेणैवागतं विप्रं तापसंसनराधिपः वर्षेणैवागतं विप्रं तापसंस नराधिपः प्रत्युद्गम्य मुनिं प्रह्वः शिरसा च महीं गतः प्रत्युद्गम्य मुनिं प्रह्वः शिरसा च महीं गतः वर्षेणैवागतं विप्रं तापसंस नराधिपः प्रत्युद्गम्य मुनिं प्रह्वः शिरसा च महीं गतः वर्षेणैवागतं विप्रं तापसंसनराधिपः प्रत्युद्गम्य मुनिं प्रह्वः शिरसा च महीं गतः अर्घ्यं च प्रददौ तस्मै अर्घ्यं च प्रदधौ स्वमहाप्राण अर्घ्यं च प्रददौ तस्मै न्यायतः सुसमाहितः न्यायतः सुसमाहितः वव्रे प्रसादं विप्रेन्द्रान् वव्रे प्रसादं विप्रेन्द्रान् मा विप्रं मन्युराविशेत् मा विप्रं मन्युराविशेत् अर्घ्यं च प्रददौ तस्मै न्यायतः सुसमाहितः अर्घ्यं च प्रददौ तस्मै न्यायतः सुसमाहितः वव्रे प्रसादं विप्रेन्द्रान् वव्रे प्रसादं विप्रेन्द्रान् मा Sorry. Oh, I should say that. वव्रे प्रसादं विप्रेन्द्रान् मा विप्रं मन्युराविशेत् वव्रे प्रसादं विप्रेन्द्रान् मा विप्रं मन्युराविशेत् अर्घ्यं च प्रददौ तस्मै न्यायतः सुसमाहितः वव्रे प्रसादं विप्रेन्द्रान् मा विप्रं मन्युराविशेत् अर्घ्यं च प्रददौ तस्मै न्यायतः सुसमाहितः वव्रे प्रसादं विप्रेन्द्रान् मा विप्रं मन्युराविशेत् अन्तःपुरं प्रवेश्यास्मै अन्तःपुरं प्रवेश्यास्मै कन्यां दत्त्वा यथा विधि कन्यां दत्त्वा यथा विधि शान्तां शान्तेन मनसा शान्तां शान्तेन मनसा राजा हर्षमवापसः राजा हर्षमवापसः अन्तःपुरं प्रवेश्यास्मै कन्यां दत्त्वा यथा विधि अन्तःपुरं प्रवेश्यास्मै कन्यां दत्त्वा यथा विधि शान्तां शान्तेन मनसा राजा हर्षमवापसः शान्तां शान्तेन मनसा राजा हर्षमवापसः अन्तःपुरं प्रवेश्यास्मै कन्यां दत्त्वा यथा विधि शान्तां शान्तेन मनसा राजा हर्षमवापसः अन्तःपुरं प्रवेश्यास्मै कन्यां दत्त्वा यथा विधि शान्तां शान्तेन मनसा राजा हर्षमवापसः एवं सन्न्यवसे सन्न is द्वित्वा एवं सन्न्यवसत् तत्र एवं सन्न्यवसत् तत्र
सर्वकामैः सुपूजितः सर्वकामैः सुपूजितः ऋष्यशृङ्गो महातेजाः ऋष्यशृङ्गो महातेजाः शान्तया सह भार्यया शान्तया सह भार्यया ॐ तत्सत् ॐ तत्सत् इत्यार्षे इत्यार्षे श्रीमद् रामायणे श्रीमद् रामायणे वाल्मीकीये वाल्मीकीये आदिकाव्ये आदिकाव्ये बालकाण्डे बालकाण्डे दशमः सर्गः दशमः सर्गः एवं सन्न्यवसत् तत्र सर्वकामैः सुपूजितः एवं सन्न्यवसत् तत्र सर्वकामैः सुपूजितः यस्य शृङ्गो महातेजाः शान्तया सह भार्यया ऋष्यशृङ्गो महातेजाः शान्तया सह भार्यया एवं सन्न्यवसत् तत्र सर्वकामैः सुपूजितः Visarga is not there. There is no visarga. एवं सन्न्यवसत् तत्र सर्वकामैः सुपूजितः ऋष्यशृङ्गो महातेजाः शान्तया सह भार्यया ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे दशमः सर्गः Hari Om Tat Sat. हरि ओम तत्सत् एवं सन्न्यवसत् तत्र सर्वकामैः सुपूजितः ऋष्यशृङ्गो महातेजाः शान्तया सह भार्यया ॐ तत्सत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे दशमः सर्गः हरि ओम तत्सत्. Again, with His glory and His krupa, we could complete this chapter. We are having few minutes in hand, so we'll not waste time. We will get into 11th canto. Lataji, you can please come over. Not 11th canto, sorry, 11th sarga. एकादश सर्गः एकादश सर्गः भूय एव हि राजेन्द्रः भूय एव हि राजेन्द्रः शृणु मे वचनं हितम् शृणु मे वचनं हितम् यथा सदेव प्रवरः यथा सद्देव प्रवरः कथयामास बुद्धिमान् कथयामास बुद्धिमान् भूय एव हि राजेन्द्रः शृणु मे वचनं हितम् भूय एव हि राजेन्द्रः शृणु मे वचनं हितम् यथा सदेव प्रवरः कथयामास बुद्धिमान् यथा सदेव प्रवरः कथयामास बुद्धिमान् भूय एव हि राजेन्द्रः शृणु मे वचनं हितम् यथा सद्देव प्रवरः कथयामास बुद्धिमान् भूय एव हि राजेन्द्रः शृणु मे वचनं हितम् यथा सदेव प्रवरः कथयामास बुद्धिमान् इक्ष्वाकूणाङ्कुले जातः इक्ष्वाकूणाङ्कुले जातः भविष्यति सुधार्मिकः भविष्यति सुधार्मिकः नाम्ना दशरथो राजा नाम्ना दशरथो राजा
श्रीमान् सत्यप्रतिश्रवः श्रीमान् सत्यप्रतिश्रवः इक्ष्वाकूणाङ्कुले जातः भविष्यति सुधार्मिकः इक्ष्वाकूणाङ्कुले जातः भविष्यति सुधार्मिकः नाम्ना दशरथो राजा श्रीमान् सत्यप्रतिश्रवः नाम्ना दशरथो राजा श्रीमान् सत्यप्रतिश्रवः इक्ष्वाकूणाङ्कुले जातः भविष्यति सुधार्मिकः नाम्ना दशरथो राजा श्रीमान् सत्यप्रतिश्रवः इक्ष्वाकूणाङ्कुले जातः भविष्यति सुधार्मिकः नाम्ना दशरथो राजा श्रीमान् सत्यप्रतिश्रवः अङ्गराजेन सख्यञ्च अङ्गराजेन सख्यञ्च तस्य राज्ञो भविष्यति तस्य राज्ञो भविष्यति कन्या चास्य महाभागा कन्या चास्य महाभागा अन्तानाम भविष्यति शान्तानाम भविष्यति अङ्गराजेन सख्यञ्च तस्य राज्ञो भविष्यति अङ्गराजेन सख्यञ्च तस्य राज्ञो भविष्यति कन्या चास्य महाभागा शान्तानाम भविष्यति कन्या चास्य महाभागा शान्तानाम भविष्यति अङ्गराजेन सख्यञ्च तस्य राज्ञो भविष्यति कन्या चास्य महाभागा शान्तानाम भविष्यति अङ्गराजेन सख्यञ्च तस्य राज्ञो भविष्यति कन्या चास्य महाभागाः भागाः कन्या चास्य महाभागाः विसर्ग we have to give शान्तानाम भविष्यति भागाः Do you want me to repeat it? No. पुत्रस्त्वङ्गस्य राज्ञस्तु पुत्रस्त्वङ्गस्य राज्ञस्तु रोमपाद इति श्रुतः रोमपाद इति श्रुतः कंसराजा दशरथः कंसराजा दशरथः गमिष्यति महायशाः गमिष्यति महायशाः पुत्रस्त्वङ्गस्य राज्ञस्तु रोमपाद इति श्रुतः पुत्रस्त्वङ्गस्य राज्ञस्तु रोमपाद इति श्रुतः कंसराजा दशरथः गमिष्यति महायशाः कंसराजा दशरथः गमिष्यति महायशाः पुत्रस्त्वङ्गस्य राज्ञस्तु रोमपाद इति श्रुतः कंसराजा दशरथः गमिष्यति महायशाः पुत्रस्त्वङ्गस्य राज्ञस्तु रोमपाद इति श्रुतः कंसराजा दशरथः गमिष्यति महायशाः अनपत्योऽस्मि धर्मात्मन् न एण्डिङ्ग् अनपत्योऽस्मि धर्मात्मन् शान्ता भर्ता मम क्रतुम् शान्ता भर्ता मम क्रतुम् आहरे तत्त्वया ज्ञप्तः त्वया द्वित्वा आहरे तत्त्वया ज्ञप्तः सन्तानार्थं कुलस्य च सन्तानार्थं कुलस्य च अनपत्योऽस्मि धर्मात्मन् शान्ता भर्ता मम क्रतुं द्वित्वा अनपत्योऽस्मि धर्मात्मा अनपत्योऽस्मि
सत्योऽस्मि धर्मात्मन् शान्ता भर्ता मम क्रतुम् आहरे तत्त्वया ज्ञप्तः सन्तानार्थं कुलस्य च. अनपत्योऽस्मि धर्मात्मन् शान्ता भर्ता मम क्रतुम् आहरे तत्त्वया ज्ञप्तः सन्तानार्थं कुलस्य च. I think we can stop over here and we'll continue next week. We will complete that chapter also, and without stopping we will go into the 12th canto as well. Please read the names and come. It's really very beautiful story to know how they got married and what is happening on that. Any So, pronunciation Varshaji, doubts? oh, it's not to do with the pronunciation. So this Shanta was actually Dasharatha's daughter, is it? Through some other wife. Is it like something like that? No, because that portion was given, right? So that time it had happened. Oh no, there is one more story for that. I'll come back on that. There is one more story. Yes, we'll Yeah. come on that. Oh, okay, right. I had heard about it, but this is the first time I'm reading that she married Rishi and she came back to her father's house. Okay. There is, I'll come back with clarity because I'll not put any doubt. Any more queries? Let's stop. Okay, for one more today. doubt. I know it may not be very, you might have told it before. Sometimes, in the middle of the pada, it ends in a O, but we always change it to a visarga. Why do we have to change it, or we can read the entire thing without a break? You change it. So it was covered in the Sandhi Varga last Wednesday. Definitely watch that. Yes, Sandhi I know. class. I know. That's why I'm asking you. Yes, Because so we have to change. sometimes in the book, some other Bhagavad Gita books, you always find it ends in a O. And so When I'm we just... stop for our chanting rule, whenever we stop for a pada, we have to change the Sandhi and stop. Okay, that's We what I cannot wanted to stop with the clarify. Sandhi. Yeah. It's there. Our same rule continues. We can't stop on a Sandhi and break a pada. We break a pada with the Sandhi rule. Okay. Yes, just Okay. wanted to clarify. Yes. Okay, why no one has participated in Gita competition today? Ajit ji, Lata ji, only both of you are in front of me. That's why I can ask you both. But I'm First little chapter sure. was not good enough. So No. practice is Anyways. not enough. Didn't have the time, Varshaji. Too much pressure at home already. Too many things happening. Oh, For but me, this is it's 1 year last ago priority. announced today. 1 year announced ago. I know. 1 year ago announced what I'm speaking. Am I this something? Let's see. Anyways. Okay, so none of the, but there was a good amount of other group which were getting trained. So I'm A lot of happy with that. youngsters. Also, and some office goers and housewives as well. Very So, good. but at least the result of yesterday's thing, so many children are selected for the next week as finalists. One has got second prize already. Youngest group, no one about 10 shlokas. Anyways, yeah, so it was a little shocking for me to see that nobody participated because I never asked about it. Okay, let's end today's session. Om Purnamadah Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate. Om Shanti Shanti Shanti. Hari Om Shri Gurubhyo Namaha. Hari Om Shri Sita Ramachandrarpanamastu. Hari Om everyone. See you all next week. Hari Om. धन्यवादः Hari Om. शुभरात्रि Shubharatri. Hari Om. Hari Om. Varshaji, Hari Om. Hari Om, thank you. हरि ओम वर्षा जी
Hari Om Ji.